नमस्कार, कश्मीरी पंडित कल्चर में मैं उज्जवल हांडू आपका स्वागत करती हूँ। आज के वीडियो में मैं आपके लिए लेकर आई हूँ कश्मीरी हिंदू समाज द्वारा गाए जाने वाला श्री शिव महिम्न स्तोत्र। इसमें कुछ श्लोक शेष भारत में गाए जाने वाले स्तोत्र से भिन्न रहते हैं। इसे मेरे साथ गाया है श्रीमती चंपी कौल जी ने। तो आइए इसे सुनते हैं। आदिनामग्दं दिव्यं यादिनामूलकृन्तानाम् उपद्रवाणां दलेन महादेवमुपास्महे। अहं पापी पाप शपण निपुणा शंकर भवान। अहं भीतो भीता भय वितरणे ते व्यसनिता। अहं दीनो दीनो धरण विधि सज्जस तदितरत्। न जाने हम वक्तुं करु सकल शोचे मयि कृपा। जनस्त्वद्पादाब्ज श्रवण मनन ध्यान निपुणः। स्वयं ते विस्तीर्णा न खलु करुणा तेषु करुणा। भवेलीने दीने मयि मननहीने न करुणा। कथं नाथ ख्यातस्त्वमसि करुणा सागर इति। महिम्ना पारन्ते परम विदुषो यद्य सदृशी। स्तुति ब्रह्मादीनामपि तद्वसन्ना त्वयि गिरः। अथावाच सर्वस्वमति परिणामावधि गृह्णन्। ममापेश स्तोत्रे हर निरपवाद परिकर। अतीत पन्थानं तव च महिमा वाङ्मनसयो। रतद्व्यावृत्त्यायं चकितमभिधत्ते श्रुतिरपि। सकस्य स्तोतव्य सतिविदगुणः कस्य विषयः। पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्फीता वाच परममृतं निर्मितवत्। तव ब्रह्मन् किं वागपि सुरगुरो विस्मयपदम्। मम त्वेतां वाणी गुणकथन पुण्ये भवत। पुनामि चरिथेशिं पुरमथन बुद्धिर्व्यवसिता। तवैश्वर्यं यत् जगदुदयरक्षा प्रलयकृत्। त्रयी वस्तु व्यस्तं त्रिषु गुणभिन्नासु तनुषु। अभव्यानामस्मिन् वरद रमणीयां रमणी। विहन्तुं व्याक्रोशी विदध इहैके जडधियः। किमिह किं काय सखलु किमुपायस्त्रिभुवनम्। किमाधारो दाता सृजति किमुपादान इति च। अथर्क्यैश्वर्यै त्वय्यनवसरि दुःस्थो हतधियः। कुतर्कोऽयं कांश्चिन्मुखरयति मोहाय जगत्। अजन्मानो लोका किमवयवन्तोऽपि जगता। मधिष्ठातारं किं भवविधिरनादृत्य भवति। अनीशो वा कुर्याद् भुवन जनने का परिकरो। यतो मन्दास्त्वां प्रत्यमरवर संशेरत इमे त्रयी साङ्ख्यां योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पाठ्यमिति च। रुचीनां वैचित्रादृजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णविव। महोक्षखट्वाङ्गं परशुरजिनं भस्मफणिना कृपालं चेतीय तव वरद तन्त्रोपकरणम्। सुरास्तां तां हृदिं ददति तु भवद्भ्रूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलमपरस्तं ध्रुवमिदं परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये। समस्तेऽपि तस्मिन् पुरमथन्तैर्विस्मितिव सुवञ्जिनेमि त्वां न खलु ननु दृष्टा मुखरिता। तवैश्वर्यं यत्नाद्यदुपरि विरिञ्चिर्हरिरद परिच्छेतुं याता वनलमनलसन्द वपुषः। ततो भक्ति श्रद्धा भर्गुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थिताभ्यां तव किमनुवृत्तिर्न फलति। अयत्नादासाद त्रिभुवनमवैरे व्यतिकरं दशास्यो यद्बाहूनभृतरणकण्डुपरवशान् शिरपद्मश्रेणी रचितचरणाम्बोरुहबले। स्थिरायास्त्वद्भक्तेस्त्रिपुरहरिविस्फुजितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनं। बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः अलभ्या पाताले प्यलसचलिताङ्गुष्ठशिरसि। प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो मुयति खलः। यदृद्धिं सूत्राम्णो जरदि परिमोचैरपि सती मध्यश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः। न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोर् न कस्य उन्नत्यै भवति शिरस्यै व्यवनतिः। अकाण्ड ब्रह्माण्ड शयचकित देवासुरकृपा विधेयस्यासीदस्त्रिनयन विषं संहृतवत्। सकल्माष कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गव्यसनिन। असीदार्था नैव क्वचिदपि सदेवासुरनरे निवरितन्ते नित्यं जगति जैनो यस्य विशिखा। पश्यन्निश्वामितरसुरसाधारणमभूत् स्मर स्मर त्वय्यात्मा नहि वशिषुपथ्यं परिभव। महीपादादाता व्रजति सहसा संशयपदम्। पदं विष्णोर्भ्राम्याद्भुजपरिगरुणाग्रहगणम् मुहुर्द्यौदौस्थ्यं यात्यनिभृतजटा ताडिततटा जगद्रक्षायै त्वं नटसि ननु वामैव विभुता वियद्व्यापी तारागणगुणितफेनोद्गमरुचि प्रवाहो वारां यः पश्यत् लघुदृष्टा शिरसि ते जगद्दीपाकारं जलधिवलयं तेन कृतमि तनेनैवोनेयं धृतमहिम दिव्यं तव वपुः रथशोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणि शर इति दिदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिर्विधेयै क्रीडन्तो न खलु परतन्त्रा प्रबुधिय हरिस्ते सहस्रं कमलबलिमादाय पदयोर् यदेकोने तस्मिन् निजमुद्हरन्नेत्रकमलं गतो भक्त्युद्रेत्र परिणतमसौ चक्रवपुष त्रयाणां रक्षायै त्रिपुरहरजागर्ति जगतां कृतौ सुप्ते जाग्रत् त्वमसि फलयोगे कृतमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य कृतुषु फलदान प्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा दृढपरिकर कर्मसु जना क्रियादक्षो दक्ष कृतुपतिरदिशस्तनुभृतां ऋषीणामात्विजं शरणदसदस्यासुरगणाः कृतुभ्रंशस्त्वत्तः कृतुफलविधान व्यसनिनो ध्रुवं कर्तु श्रद्धा विदुर्मविचाराय हिमखा प्रजानाथं नाथ प्रसवमभिकं स्वां दुहितरं गतं रोहिद्भूतां ऋर्महिषुमृषस्य वपुषा धनुष्पाणेर्यातं दिवमपि सपत्रा कृतममुं त्रिसन्तं तेजापि त्यजति न मृगव्याधरभसः अपूर्वं लावण्यं विवसनतनोस्ते विमृशतां मुनीनां दाराणां समजनि सकोऽपि व्यतिकर यतो भग्ने गृह्ये सकृदपि सपर्यां विदधतां ध्रुवं मोक्षोशीलं किमपि पुरुषार प्रसविते स्वलावण्याशंसाधृतधनुषि मोहनाय तणवत् पुरा पुष्टं दृष्ट्वा पुरमदन पुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्दघटना दवैते त्वामद्दावत् वरद मुग्धा युवतयः शमशानेशा क्रीडा स्मरहर पिशाचा सहचराश् चिताभस्मालेप सगपिनकरोटि परिकर अमङ्गल्यं शीलं तव भवतु नामैवमखिलं। तथापि स्मर्तॄणां वरद परमं मङ्गलमसि। मना प्रत्यचित्रे सविदमवदायात मरुत प्रहिष्य द्रोमाण प्रमद सलिलोत संगत दृश्य। यदा लोक्याह्लादं हृदय इव निमज्जामृतमये ददत्यन्तस्तं किमपि यमिनस्ततिल्भवान्। अमर्कस्त्वं सोमस्त्वमसि पवनस्त्वमुद्वः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च। परिच्छिन्नामेवं त्वयि परिणता बिभ्रति गिरं न विद्मस्तत्त्वं वथमिह तु यत्त्वं न भवसि। त्रयीं तिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरानकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्न विकृति। तुरीयं ते नाम ध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तं त्वां शरणद गृह्णात्योमिति पदम्। भव शर्वो रुद्रो पशुपतिरथोग्रसः महान् तथा भीमेशानाविति यद्विधानाष्टकमिदम्। अमुष्मिन् प्रत्येकं प्रविचरति देवा श्रुतिरपि प्रियायास्मै दाने प्रणिहित नमस्योऽस्मि भवते। वपुष्पादुर्भावादनुमितिमिदं जन्मनि पुरा पुरारे नैवाहं क्वचिदपि भवन्तं प्रणतवान्। न मन्मुक्तः सम्प्रत्यतनुरहमग्रे प्रणतिमान्। महेश क्षन्तव्यं तदिदमपराधद्वयमपि। महेश क्षन्तव्यं तदिदमपराधद्वयमपि। नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमः। नमः शोधिष्ठाय स्मरहरिमहिष्ठाय च नमः। नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः। नमः सर्वस्मै ते तदिदमतिं सर्वाय च नमः। बहल रज से विश्वोत्पत्तौ भवाय नमो नमः। प्रबल तम से तत्संहारे हराय नमो नमः। जन सुख कृते सत्वोद्रिक्तौ मृडाय नमो नमः। ब्रह्मसि पदेन स्त्रैगणेर् शिवाय नमो नमः। श्री पुष्पदन्त मुख पंकज निर्गतेन स्तोत्रेण किल विहरे हर प्रियेण कंठ स्थितेन पठितेन समाहितेन सुप्रीत नितो भवति भूतपतिर्महेश। ॐ इति श्री शिव महिम्न स्तोत्रं सम्पूर्णम्।